नमः संस्कृताय श्रीलोगाक्षिभास्करप्रणीतः अर्थसंग्रहः मूलवाचनम् मङ्गलाचरणं वासुदेवं रमाकान्तं नत्वा लोगाक्षिभास्करः कुरुते जैमिनीनये प्रवेशायार्थसंग्रहम्। तत्रारम्भकसूत्रावतरणम् अथ परमकारुणिको भगवान् जैमिनिर्धर्मविवेकाय द्वादशलक्षणीं प्रणिनीय तत्रादौ धर्मजिज्ञासां सूत्रयामास अथातो धर्मजिज्ञासेति। अत्राथ शब्दो वेदाध्ययनान्तर्यवचनः अतः शब्दो हि वेदाध्ययनस्य दृष्टार्थत्वं ब्रूते। धर्मविचारशास्त्रस्यावश्यकता स्वाध्यायोऽधीतव्य इत्यध्ययनविधौ तदध्ययनस्यार्थज्ञानरूपदृष्टार्थकत्वेन व्यवस्थापनात् तथा च वेदाध्ययनानन्तरं यतोऽर्थज्ञानरूपदृष्टार्थकं तरध्ययनमतो हेतोर्धर्मस्य वेदार्थस्य जिज्ञासा कर्तव्येति शेषः। जिज्ञासापदस्य विचारे लक्षणा अतो धर्मविचारशास्त्रमिदमारम्भणीयमिति शास्त्रारम्भसूत्रार्थः। धर्मलक्षणप्रश्नः अथ को धर्मः किं तस्य लक्षणमिति चेत् उच्यते यागादिरेव धर्मः। तल्लक्षणं वेदप्रतिपाद्यः प्रयोजनवदर्थो धर्म इति। प्रयोजनेति व्याप्तिवारणाय प्रयोजनवदिति। भोजनादावतिव्याप्तिवारणाय वेदप्रतिपाद्य इति। अनर्थकफलकत्वादनर्थभूते शेनादावतिव्याप्तिवारणायार्थ इति। वेदस्य धर्मप्रतिपादकत्वं न च चोदनालक्षणोऽर्थो धर्म इति सौत्रतल्लक्षणविरोधः चोदनापदस्य विधिरूपवैदिकदेशपरत्वादिति वाच्यं तत्रापि चोदनाशब्दस्य वेदमात्रपरत्वात् वेदस्य सर्वस्य धर्मतात्पर्यवत्वेन धर्मप्रतिपादकत्वात्। भावनाविचारः उभाभ्यामप्यंसाभ्यां भावनैवोच्यते। भावना नाम भवितुर्भवनानुकूलो भावयितुर्व्यापारविशेषः। सा द्विधा शाब्दी भावना आर्थी भावना चेति। शाब्दी भावना तत्र पुरुषप्रवृत्त्यनुकूलो भावयितुर्व्यापारविशेषः शाब्दी भावना। सा च लिङ्गशेनोच्यते। लिङ्गश्रवणेयं मां प्रवर्तयति मत्प्रवृत्त्यनुकूलव्यापार वानयमिति नियमेन प्रतीतेः। यद्यस्मात् शब्दान् नियमतः प्रतीयते तत्तस्य वाच्यं। यथा गामानयेत्यस्मिन् वाक्ये गोशब्दस्य गोत्वम्। शाब्द्या लौकिकवैदिकभेदौ स च व्यापारविशेषो लौकिकवाक्ये पुरुषनिष्ठोऽभिप्रायविशेषः। वैदिकवाक्ये तु पुरुषाभावलिङ्गादिशब्दनिष्ठ एव अतएव शाब्दिभावनेति व्यवह्रियते। सा च भावनांशत्रयमपेक्षते साध्यं साधनमिति कर्तव्यतां च। किं भावयेत् केन भावयेत् कथं भावयेदिति। तत्र साध्याकांक्षायां वक्ष्यमाणां शत्रयोपेता आर्थिभावना
साध्यत्वेनान्वेति एकप्रत्ययगम्यत्वेन समानाभिधानश्रुतेः संख्यादीनामेकप्रत्ययगम्यत्वे प्रयोगत्वान्न साध्यत्वेनान्वयः। साधनाकांक्षायां लिंगादिज्ञानं करणत्वेनान्वेति तस्य च करणत्वं न भावनोत्पादकत्वेन तत्पूर्वमपि तस्याः शब्दे सत्वात्, किन्तु भावनाज्ञापकत्वेन शब्दभावना भाव्य निर्वर्तकत्वेन वा। इति कर्तव्यताकांक्षायामर्थवादज्ञाप्य प्राशस्त्यमिति कर्तव्यतात्वेनान्वेति। आर्थी भावना लक्षणम प्रयोजनेच्छाजनितक्रिया विषय व्यापार आर्थी भावना सा चाख्यातत्वांशेनोच्यते आख्यात सामान्यस्य व्यापारवाचित्वात्। आर्थी भावनायाः अंशत्रयम् साप्यंशत्रयमपेक्षते साध्यं साधनमिति कर्तव्यतां च किं भावयेत् केन भावयेत् कथं भावयेदिति तत्र साध्याकांक्षायां स्वर्गादिफलं साध्यत्वेनान्वेति साधनाकांक्षायां यागादिः करणत्वेनान्वेति इति कर्तव्यताकांक्षायां प्रयाजाद्यंगजातमिति कर्तव्यतात्वेनान्वेति। वेद लक्षण विचारः अथ को वेद इति चेत् उच्यते अपौरुषेयं वाक्यं वेदः स च विधि मंत्र नामधेय निषेधार्थवाद भेदात् पंचविधः। विधि मीमांसा तत्र जातार्थज्ञापको वेदभागो विधिः स च तादृश प्रयोजन पदार्थ विधानेनार्थवान् यादृशं चार्थं प्रमाणान्तरेण प्राप्तं विधत्ते यथा अग्निहोत्रं जुहुयात् स्वर्गकाम इति विधिर्मानान्तरेण प्राप्तं स्वर्गप्रयोजनवद्धोमं विधत्ते अग्निहोत्र होमेन स्वर्गं भावयेदिति वाक्यार्थबोधः। यत्र कर्म मानान्तरेण प्राप्तं तत्र तदुद्देशेन गुणमात्रं विधत्ते यथा दधना जुहोतीत्यत्र होमस्याग्निहोत्रं जुहुयादित्यनेन प्राप्तत्वाद्धोमोद्देशेन दधिमात्र विधानं दधना होमं भावयेदिति। यत्र तुभयमप्राप्तं तत्र विशिष्टं विधत्ते यथा सोमेन यजेते। त्वत्र सोमयागयोरप्राप्तत्वात् सोमविशिष्टयागविधानम्। सोमपदे मत्वर्थलक्षणया सोमवता यागेनेष्टं भावयेदिति वाक्यार्थबोधः। वाक्यभेददोषपरिहारः न चोभयविधाने वाक्यभेदः प्रत्येकमुभयस्याविधानात् किन्तु विशिष्टस्यैव विधानात्। गुणविद्यादिभेदः न च ज्योतिष्टोमेन स्वर्गकामो यजेतेति विधि प्राप्त यागोद्देशेन सोमरूपगुणविधानमेवास्तु सोमेन यागं भावयेदिति किं मत्वर्थलक्षणेति वाच्यं तस्याधिकारविधित्वेनोत्पत्तिविधित्वान् संभवात्। उभयविधित्वं ननु उद्भिदा यजेत पशुकाम इत्यस्यैव ज्योतिष्टोमेन
ज्योतिष्टोमे नित्यस्याप्युत ज्योतिष्टोमेन इत्यस्याप्युत्पत्त्यधिकारविधि तमस्त्विति चेत् न दृष्टान्ते उत्पत्तिवाक्यान्तराभावेनान्यथा नोपपत्त्या तथात्वा श्रयणात् किंच ज्योतिष्टोमे नित्यस्योभयविधित्वे अनेनैव यागस्तस्य फलसम्बन्धोऽपि बोधनीय इति सुदृढो वाक्यभेदः तदपरं सोमपदे मत्वर्थलक्षणया विशिष्टविधानम्। विधिश्चतुर्विधः उत्पत्तिविधि विनियोगविधि रधिकारविधिः प्रयोगविधिश्चेति। उत्पत्तिविधिः तत्र कर्मस्वरूपमात्रबोधको विधिरुत्पत्तिविधिः यथा अग्निहोत्रं जुहोतीति अत्र च विधौ कर्मणः करणत्वेनान्वयः अग्निहोत्र होमेनेष्टं भावयेदिति। यागस्य रूपद्वयं ननु यागस्य द्वे रूपे द्रव्यं देवता च तथा च रूपाश्रवणेऽग्निहोत्रं जुहोतीति कथमुत्पत्तिविधिः। अग्निहोत्रशब्दस्य तु तत् प्रख्यन्यायेन नामधेयत्वादिति चेत् न रूपाश्रवणे तस्योत्पत्तिविधित्वात् अन्यथा रूपश्रवणात् दधना जुहोति तयमेवोत्पत्तिविधिः स्यात् तथा च अग्निहोत्रं जुहोतीति वाक्यमनर्थकं स्यात्। विनियोगविधिः अंगप्रधानसम्बन्धबोधको विधिः विनियोगविधिः यथा दधना जुहोतीति सहि तृतीयया प्रतिपन्नांगभावस्य दधनो होमसम्बन्धं विधत्ते दधना होमं भावयेदिति। गुणविधौ च धात्वर्थस्य साध्यत्वेनान्वयः क्वचिदाश्रयत्वेनापि यथा दधनेन्द्रियकामस्य जुहुयादित्यत्र दधिकरणत्वेनेन्द्रियं भावयेत् तच्च किन्निष्ठमित्याकाङ्क्षायां सन्निधिप्राप्त होम आश्रयत्वेनान्वेति। विधेः श्रुत्यादि षट् प्रमाणानि एतस्य विधेः सहकारीभूतानि षट् प्रमाणानि श्रुति लिंग वाक्य प्रकरण स्थान समाख्यारूपाणि एतत् सहकृतेनानेन विधिनांगत्वं परोद्देश प्रवृत्त कृतिसाध्यत्वरूपं पारार्थ्य परपर्यायं ज्ञाप्यते। तत्र निरपेक्षो रवः श्रुतिः सा च त्रिविधा विधात्री अभिधात्री विनियोक्त्री च तत्राद्या लिंगाद्यात्मिका द्वितीया बृह्यादिश्रुतिः यस्य च शब्दस्य श्रवणादेव सम्बन्धः प्रतीयते सा विनियोक्त्री। विनियोक्त्री श्रुतिः त्रिधा सापि त्रिविधा विभक्तिरूपा एकाभिधानरूपा एकपदरूपा चेति। तत्र विभक्तिश्रुत्या अंगत्वं यथा ब्रीहिभिर्यजेतेति तृतीया श्रुत्या ब्रीहीणां यागांगत्वं तदपि पुरोडासप्रकृतितया यथा पशोर्हृदयादिरूपहविः प्रकृतितया यागांगत्वम्। तृतीया विभक्तिरूपाया उदाहरणम्
अरुणया एकहायन्या गवा सोमं कृणाति इत्यस्मिन् वाक्ये आरुण्यस्यापि तृतीया श्रुत्या क्रयाङ्गत्वम् तदपि गोरूपद्रव्य परिच्छेदद्वारा न तु साक्षात् अमूर्तत्वात्। द्वितीया रूपाया विनियोक्त्र्या उदाहरणं बृहिन् प्रोक्षतीति प्रोक्षणस्य बृहङ्गत्वं द्वितीया श्रुत्या तच्च प्रोक्षणं न व्रीहिस्वरूपार्थं तस्य तेन विना पिपपत्तेः किन्तु पूर्वसाधनत्वप्रयुक्तं व्रीहिनप्रोक्ष यागानुष्ठाने पूर्वानुपपत्तेः एवं सर्वे स्वङ्गे स्वपूर्व प्रयुक्तमङ्गत्वं बोध्यम्। द्वितीया विनियोक्त्र्या उदाहरणम् एवं इमामगृह्णन् रशनामृतस्येत्यश्वा भिधानी मादत्त इत्यत्र द्वितीया श्रुत्या मन्त्रस्याश्चाभिधान्यङ्गत्वम्। सप्तमी विभक्ति विनियोक्त्र्या उदाहरणम् यदा हवनीय जुहोति त्याहवनीयस्य होमाङ्गत्वं सप्तमी श्रुत्या एवमन्यापि विभक्तिश्रुत्या विनियोगो ज्ञेयः। पशुना यजेते तत्रैकत्वपुंस्तयोः समानाभिधानश्रुत्या कारकाङ्गत्वं यजेतेत्याख्याताभिहितसंख्याया भावनाङ्गत्वं समानाभिधानश्रुतेरेव पदश्रुत्या च यागाङ्गत्वम्। अमूर्ताया अपि भावनाङ्गत्वं न चामूर्तायास्तस्याः कथं भावनाङ्गत्वमिति वाच्यं कर्तृपरिच्छेदद्वारा तदुपपत्तेः कर्ता चाक्षेपलभ्यः। भावनाया आख्यातवाच्यत्वम् आख्यातेन हि भावनोच्यते सा च कर्तारं विना नुपपन्नेति तमाक्षिपति। सेयं श्रुतिलिङ्गादिभ्यः प्रबला लिङ्गादिषु न प्रत्यक्षो विनियोजकः शब्दोऽस्ति किन्तु कल्प्यः। यावच्च तैर्विनियोजकशब्दः कल्प्यते तावत् प्रत्यक्षया श्रुत्या विनियोगस्य कृतत्वेन तेषां कल्पकत्वशक्तेर्व्याहतत्वात्। अत एवेन्द्रिया लिङ्गान्नेन्द्रोपस्थानार्थत्वं किन्तु ऐन्द्रया गार्हपत्यमुपतिष्ठत इत्यत्र गार्हपत्यमिति द्वितीया श्रुत्या गार्हपत्योपस्थानार्थत्वम्। लिंगनिर्वचनम् शब्द सामर्थ्यं लिंगं यथाहुः सामर्थ्यं सर्वशब्दानां लिंगमित्यभिधीयते इति। सामर्थ्यं रूढिरेव तेन समाख्यातोऽस्याभेदः। यौगिकशब्दसमाख्यातो रूढ्यात्मकलिङ्गशब्दस्य भिन्नत्वात् तेन बर्हिर्दैव सदनं दामीति मन्त्रस्य कुशलवनाङ्गत्वं न तूलपादिलवनाङ्गत्वं तस्य बर्हिद्रामिति लिङ्गात्तल्लवनं प्रकाशयितुं समर्थत्वात्। एवमन्यत्रापि लिङ्गाद् विनियोगो द्रष्टव्यः। तदिदं लिङ्गं वाक्यादिभ्यो बलवत् अतएव स्योनं ते सदनं कृणोमीति मन्त्रस्य पुरोडाससदनकरणाङ्गत्वं
सदनं कृणोमीति लिंगात् न तु वाक्यात्। वाक्य निर्वचनम समभिव्याहारो वाक्यम समभिव्याहारश्च साध्यत्वादि वाचक द्वितीयाद्य भावेपि वस्तुतः शेषि वाचक पदयोः सहोच्चारणं यथा यस्य पर्णमयी जुहुर्भवति न स पापं श्लोकं शृणोति। अत्र पर्णता जुहुः समभिव्याहारादेव पर्णताया जुहंगत्वं न चानर्थक्यम् अन्यथापि जुहुः सिद्धत्वादिति वाच्यं जुहुः शब्देन तत्साध्यापूर्वलक्षणात्। तथा च वाक्यार्थः पर्णतया वत्त हविर्धारणद्वारा जुहपूर्व भावयेदिति। एवं च पर्णतया यदि जुहुः क्रियते तदैव तत्साध्यमपूर्वं भवति नान्यथेति गम्यत इति न पर्णताया वैयर्थ्यम्। अवत्तः विर्धारणद्वारेति चावश्यं वक्तव्यम्। अन्यथा श्रुवादिष्वपि पर्णतापत्तेः सेयं पर्णता अनारभ्याधितापि सर्वप्रकृति स्वेवान्वेति न विकृतिषु तत्र चोदकेनापि तत्प्राप्तिसंभवात् पौनरुक्त्यापत्तेः। प्रकृतिविकृतिलक्षणं यत्र समग्रांगोपदेशः सा प्रकृतिः यथा दर्शपूर्णमासादिः तत्प्रकरणे सर्वांगपाठात्। यत्र न सर्वांगोपदेशः सा विकृतिः यथा शौर्यादिः तत्र कतिपयांगानामतिदेशेन प्राप्तत्वात् अनारभ्य विधिः सामान्य विधिः। तदिदं वाक्यं प्रकरणादिभ्यो बलवत् अतएव इंद्राग्नि इदं हविः इत्यादिरेकवाक्यत्वादर्शांगत्वं न तो प्रकरणादर्शपूर्णमासांगत्वम्। प्रकरण निरूपणम् उभयाकांक्षा प्रकरणम् यथा प्रयाजादिषु समिधो यजति इत्यादि वाक्ये फल विशेषस्य निर्देशात् समिद्यागेन भावयेदिति बोधानन्तरं किमित्युपकार्याकांक्षा दर्शपूर्णमासवाक्येऽपि दर्शपूर्णमासाभ्यां स्वर्ग भावयेदिति बोधानन्तरं कथमित्युपकारकाकांक्षा इत्थं चोभयाकांक्षा प्रयाजादीनां दर्शपूर्णमासांगत्वम्। प्रकरणद्वैविध्यं तच्च प्रकरणं द्विविधं महाप्रकरणमवान्तरप्रकरणं चेति। महाप्रकरणं तत्र मुख्यभावना संबंधी प्रकरणं महाप्रकरणं तेन च प्रयाजादीनां दर्शपूर्णमासांगत्वम्। एतच्च प्रकृतावेव उभयाकांक्षाः संभवान् न तु विकृतौ। तत्र प्रकृतिवद् विकृतिः कर्तव्ये त्रिदेशेन कथं भावाकांक्षया उपशमेन पूर्वांगानामप्युभयाकांक्षया विनियोगा संभवात्। तस्मादपूर्वांगानां स्थानादेव विकृत्यर्थत्वमिति। अवान्तरप्रकरणम् अंगभावना संबंधी प्रकरणम् अवान्तरप्रकरणं तेन चाभिक्रमणादीनां प्रयाजाद्यंगत्वं तच्च
संदन संदंसेनैव ज्ञायते तदभावे चाविशेषात् सर्वेषां फलभावना कथं भावेन ग्रहणग्रसंगेन प्रधानांगत्वापत्तेः। संदंसलक्षणम् एकांगानुवादेन विधीयमानयो रंगयोरन्तराले विहितत्वं संदंशः यथाभिक्रमणे तर्हि समानयते जुह्वाम् उपभृतस्तेजो वा इत्यादिना प्रयाजानुवादेन किंचिदंगं विधाय विधीयते यस्यैवं विदुषः प्रयाजा युज्यन्ते प्रेभ्यो लोकेभ्यो भ्रातृव्यान् दुरतेभिक्रामं जुहोत्यभिजित्यै इति तदनन्तरं यो वै प्रयाजानां मिथुनं वेदे त्यादिना किंचिदंगं विधीयते। अतः प्रयाजांगमध्ये विहितमभिक्रमणं तदंगं प्रयाजैरपूर्वं कृत्वा यागोपकारं भावयेदिति जाते कथमेभिरपूर्वं कर्तव्यमिति कथं भावाकांक्षायाः सत्वात् सा च संदंस पठितैरभिक्रमणादिभिः शाम्यति। न चांग भावनायाः कथं भावाकांक्षा भावः भावना सामान्येन तत्रापि तत्संभवात्। तदिदं प्रकरणं क्रियाया एव साक्षात् विनियोजकं द्रव्यगुणयोस्तु तद्वारा तथा हि यजेत स्वर्गकाम इत्यत्र फलभावनायां कथं भावाकांक्षायां सन्निधि पठिता श्रूयमाण फलकं क्रियाजातमुपकार्या कांक्षेति कर्तव्यतात्वेनान्वेति क्रियाया एव लोके कथं भावाकांक्षाया मन्वयदर्शनात्। न हि कुठारेण छिन्द्यादित्यत्र कथं भावाकांक्षोच्चार्यमाणोऽपि हस्तोन्वेति किन्तु हस्तेनोद्यम्य निपात्येति उद्यमननिपातने एव हस्तस्य तद्द्वारैवान्वेतीति सार्वजनीनमेतत्। इदं च स्थानादिभ्यो बलवत् अत एवाक्षैर्दिव्यति राजन्यं जिनातीति देवनादयो धर्मा अभिसेचनीयसन्निधौ पठिता अपि स्थानान्न तदंगं किन्तु प्रकरणाद्राजसोयांगमिति। स्थाननिरूपणं देशसामान्यं स्थानं तद्विविधं पाठसादेश्यमनुष्ठानसादेश्यं चेति। स्थानं क्रमश्चित्यनर्थान्तरं पाठसादृश्यमपि द्विविधं यथा संख्यपाठः सन्निधिपाठश्चेति। पाठसादृश्येन विनियोगः तत्र ऐन्द्राग्रमे का दशकपालं निर्वपेत् वैश्वानरं द्वादशकपालं निर्वपेदित्येवं क्रमविहितेषु इन्द्राग्निरोचनादिव इत्यादीनां याज्यानुवाक्यामन्त्राणां यथासंख्य प्रथमस्य प्रथमं द्वितीयस्य द्वितीयमित्येवं रूपो विनियोगो यथासंख्यपाठात्। प्रथमपठितमन्त्रस्य हि कैमर्थ्याकांक्षायां प्रथमतो विहितं कर्मैव प्रथममुपदिष्ठते समानदेशत्वात्। एवं द्वितीयमन्त्रस्यापि वैकृताङ्गानां प्राकृताङ्गानुवादेन विहितानां संदंसपतितानां विकृत्यर्थत्वं सन्निधिपाठात् यथा आमनहोमानां तेषां हि कैमर्थ्याकांक्षायां फलं विकृत्य पूर्वमेव भाव्यत्वेन सम्बध्यते उपस्थितत्वात्
स्वतन्त्रफलकत्वे विकृतिसन्निधि पाठानर्थक्यापत्तेः। अनुष्ठानसादेश्येन विनियोगः पशुधर्माणामग्निसोमयार्थत्वमनुष्ठानसादेश्यात् औपवसत्येन्हि अग्निशोमयः पशुरनुष्ठीयते तस्मिन्नेव दिने ते धर्माः पठ्यन्ते। अतस्तेषां कैमर्थ्याकाङ्क्षायामनुष्ठेयत्वेनोपस्थितं पश्वपूर्वमेव भाव्यत्वेन सम्बध्यते। तच्च स्थानं समाख्यातः प्रबलम्, अत एव सोन्धनमन्त्रः साम्नायपात्राङ्गं पाठसादेश्यात्, न तु पौराडाशिकमिति समाख्यया पुरोडासपात्राङ्गम्। समाख्यानिरूपणं। समाख्या यौगिकः शब्दः, सा च द्विविधा, वैदिकी लौकिकी च। तत्र होतोश्चमसभक्षणाङ्गत्वं होतृचमस इति वैदिक्या समाख्यया। अध्वर्योस्तत्तत्पदार्थाङ्गत्वं लौकिक्या आध्वर्यवमिति समाख्येति संक्षेपः। तदेवं निरूपितानि संक्षेपतः श्रुत्यादीनि षट् प्रमाणानि। विनियोगविधि बोधिताङ्गानि एतत्सह कृतेन विनियोगविधिना समिदादिभिरुपकृत्य दर्शपूर्णमासाभ्यां यजेतेत्येवं रूपेण यानि विनियोज्यन्ते तान्यङ्गानि द्विविधानि सिद्धरूपाणि क्रियारूपाणि चेति। तत्र सिद्धानि जातिद्रव्यसङ्ख्यादीनि तानि च दृष्टार्थान्येव, क्रियारूपाणि च द्विविधानि गुणकर्माणि प्रधानकर्माणि च। एतान्येव सन्निपत्योपकारकाणि आरादुपकारकाणीति चोच्यन्ते। सन्निपत्योपकारकाणि कर्माङ्गद्रव्याद्युद्देशेन विधीयमानं कर्म सन्निपत्योपकारकम्। यथावघातप्रोक्षणादि। तच्च दृष्टार्थम् अदृष्टार्थं दृष्टादृष्टार्थं चेति। तत्र दृष्टार्थमवघातादि अदृष्टार्थं प्रोक्षणादि दृष्टादृष्टार्थं पशुपुरोडाशादि तद्धि द्रव्यत्यागांशेनैव अदृष्टं देवतोद्देशेन च देवतास्मरणं दृष्टं करोति। आरादुपकारकाणि द्रव्याद्यनुद्दिश्य केवलं विधीयमानं कर्म आरादुपकारकं। यथा प्रयाजादि। आरादुपकारकं च परमापूर्वोत्पत्तावेवोपयुज्यते। सन्निपत्योपकारकं तु द्रव्यदेवता संस्कारद्वारा यागस्वरूपे पिपयुज्यते। इदमेव चाश्रयीकरमित्युच्यते। तदेवं निरूपितः संक्षेपतो विनियोगविधिः। प्रयोगविधिः। प्रयोगप्राशुभावबोधको विधिः प्रयोगविधिः। स चाङ्गवाक्यैकवाक्यतापन्नः प्रधानविधिरेव। सहि साङ्गं प्रधानमनुष्ठापयन् विलम्बे प्रमाणाभावादविलम्बा परपर्यायं प्रयोगप्राशुभावं विधत्ते। न च तदविलम्बेऽपि प्रमाणभाव इति वाच्यं। विलम्बे हि अङ्गप्रधानविध्येकवाक्यतावगत तत्साहित्यानुपपत्तिः। विलम्बेन क्रियमाणयोः पदार्थयोरिदमनेन सह कृतमिति साहित्यव्यवहाराभावात्। स चाविलम्बो नीयते क्रमे आश्रियमाणे भवति। अन्यथा हि
किमेतदनन्तरमेत कर्तव्यमेतदनन्तरं वेति प्रयोगविक्षेपापत्तेः। अतः प्रयोगविधिरेव स्वविधेयप्रयोगप्राशभावसिद्ध्यर्थं नियतं क्रममपि पदार्थविशेषणतया विधत्ते। अत एवाङ्गानां क्रमबोधको विधिः प्रयोगविधिरित्यपि लक्षणम्। क्रमस्वरूपं तत्र क्रमो नाम विततिविशेषः पौर्वापर्यरूपो वा। श्रुत्यादि षट् प्रमाणानि तत्र षट् प्रमाणानि श्रुति अर्थपाठस्थान मुख्यप्रवृत्त्याख्यानि। श्रुतिलक्षणं तत्र क्रमपरवचनं श्रुतिः तच्च द्विविधं केवलक्रमपरं तद्विशिष्टपदार्थपरं चेति। तत्र वेदं कृत्वा वेदिं करोतीति केवलक्रमपरं वेदीकरणादेर्वचनान्तरप्राप्तत्वात्। वषट्कर्तुः प्रथमभक्ष इति तु क्रमविशिष्टपदार्थपरम् एकप्रसरताभङ्गभयेन भक्षानुवादेन क्रममात्रस्य विधातुमशक्यत्वात्। सेयं श्रुतिरितरप्रमाणापेक्षया बलवती तेषां वचनकल्पनद्वारा क्रमप्रमाणत्वात्। अत एवाश्चिन ग्रहस्य पाठक्रमात् तृतीयस्थाने ग्रहणप्रसक्तौ आश्विनो दशमो गृह्यत इति वचनात् दशमस्थाने ग्रहणमित्युक्तम्। अर्थक्रमलक्षणं यत्र प्रयोजनवशेन क्रमनिर्णयः सोऽर्थक्रमः। यथा अग्निहोत्रं जुहोति यवागुं पचति त्यग्निहोत्रयवागुपाकयोः। अत्र हि यवाग् वा होमार्थत्वेन तत्पाकः प्रयोजनवशेन पूर्वमनुष्ठीयते। स चायं पाठक्रमाद् बलवान्। यथा पाठं ह्यनुष्ठाने क्लिप्तप्रयोजनबाधो दृष्टार्थत्वं च स्यात् न हि होमानन्तरं क्रियमाणस्य पाकस्य किञ्चिद्दृष्टं प्रयोजनमस्ति। पाठक्रमलक्षणं पदार्थबोधकवाक्यानां यः क्रमः स पाठक्रमः। तस्माच्च पदार्थानां क्रम आश्रीयते। येन हि क्रमेण वाक्यानि पठितानि तेनैव क्रमेणाधीतान्यर्थप्रत्ययं जनयन्ति। यथा प्रत्ययं च पदार्थनामनुष्ठानं स च पाठो द्विविधः मन्त्रपाठो ब्राह्मणपाठश्चेति। तत्राग्नेयाग्निशो मीययोस्तत्तदाज्यानुवाक्यानां पाठाद्यः क्रम आश्रियते समन्त्रपाठात्। स चायं मन्त्रपाठो ब्राह्मणपाठाद् बलीयान्। अनुष्ठाने ब्राह्मणवाक्यापेक्षया मन्त्रपाठस्यान्तरङ्गत्वात्। ब्राह्मणवाक्यं हि प्रयोगात् बहिरेवेदं कर्तव्यमिति अवबोध्य कृतार्थम्। मन्त्राः पुनः प्रयोगकाले व्याप्रियन्ते अनुष्ठानक्रमस्य स्मरणक्रमाधीनत्वात्। तत्क्रमस्य च मन्त्रक्रमाधीनत्वाद् अन्तरङ्गोऽयं मन्त्रपाठ इति। प्रयाजानां समिधो यजति तनूनपातं यजति इत्येवंविध पाठक्रमाद्यः क्रमः स ब्राह्मणपाठक्रमात्। यद्यपि ब्राह्मणवाक्यान्यर्थं विधाय कृतार्थानि तथापि प्रयाजादीनां क्रमस्मारकान्तरस्याभावात् तान्येव क्रमस्मारकत्वेन स्वीक्रियन्ते। स्थानलक्षणं स्थानं नामोपस्थितिः यस्य हि देशे योऽनुष्ठीयते तत्पूर्वतने पदार्थे कृते स एव प्रथममुपस्थितो भवतीति युक्तं तस्य प्रथममनुष्ठानम्। अतएव साध्यस्के अग्निशोमीय सवनीयानुबन्ध्यानां सवनीयदेशे सहानुष्ठाने कर्तव्ये
आदौ सवनीयपशोरनुष्ठानमितरयोः पश्चात् तस्मिन् देशे आश्विनग्रहणानन्तरं सवनीयस्यैव प्रथममुपस्थितिः। तथा हि ज्योतिष्टोमे त्रयः पशुयागाः अग्निशोमीयः सवनीय आनुबन्ध्यश्चेति। ते च भिन्नदेशाः अग्निशोमीय औपवसथ्येन्हि सवनीयः सुत्याकाले अनुबन्ध्यस्त्वन्ते। साद्यस्को नाम यागविशेषः स चाव्यक्तत्वाज्योतिष्टोमविकारः। अतस्ते त्रयोऽपि पशुयागाः साद्यस्के चोदकप्राप्ताः। तेषां च तत्र साहित्यं श्रुतं सः पशुना लभेत इति। तच्च साहित्यं सवनीयदेशे तस्य प्रधान प्रत्यासत्तेः स्थानाति क्रमसाम्याच्च। सवनीयदेशे ह्यनुष्ठाने ग्रीष्मोम्यानुबन्धयोः स्वस्वस्थानातिक्रमो भवति। अग्निशोमीयदेशे तनुष्ठाने सवनीयस्य स्वस्थानातिक्रममात्रम्। अग्निशोमीयस्य सवनीयस्थानातिक्रमः अनुबन्ध्यस्य तु स्वस्थानातिक्रमः सवनीयस्थानातिक्रमश्च स्यादिति त्रयाणां स्वस्वस्थानातिक्रमः। एवमनुबन्ध्य देशेऽग्निशोमीयस्य द्रष्टव्यः स्थानातिक्रमः तथा च सवनीयदेशे सर्वेषामनुष्ठाने कर्तव्ये सवनीयस्य प्रथममनुष्ठानम्। आश्विनग्रहणानन्तरं हि सवनीयदेशः। प्रकृता बाश्विनग्रहं कृत्वा त्रिव्रतायूपं परिवीय आग्नेयं सवनीयं पशुमुपाकरोति। त्याश्विनग्रहणानन्तरं सवनीयो विहित इति। साद्यस्केऽप्याश्विनग्रहणे कृते सवनीय एवोपस्थितो भवति। अतो युगतं तस्य स्थानात् प्रथममनुष्ठानमितरयोस्तु पश्चादित्युक्तम्। मुख्यक्रमलक्षणम्। प्रधानक्रमेण योऽङ्गानां क्रमः स मुख्यक्रमः। येन हि क्रमेण प्रधानानि क्रियन्ते तेनैव क्रमेण तेषामङ्गान्यनुष्ठीयन्ते चेत् तदा सर्वेषामङ्गानां स्वैः स्वैः प्रधानैस्तुल्यं व्यवधानं भवति। व्युत्क्रमेणानुष्ठाने केषाञ्चिदङ्गानां स्वैः प्रधानैरत्यन्तमव्यवधानं केषाञ्चिदत्यन्तं व्यवधानं स्यात्। तच्चायुगतं प्रयोगविध्यवगतसाहित्यबाधापत्तेः। अतः प्रधानक्रमोऽप्यङ्गक्रमे हेतुः। अत एव प्रयाजशेषेण दावाग्नेयः विषोभिधारणं पश्चादैन्द्रस्य दध्नः आग्नेयैन्द्रिययागयोः पौर्वापर्यात्। एवं च द्वयोरभिधारणयोः स्वस्वप्रधानेन तुल्यमेकान्तरितं व्यवधानं व्युत्क्रमेणाधारे त्वाग्नेयहविरभिधारणाग्नेययागयोरत्यन्तमव्यवधानम्। ऐन्द्रदध्यभिधारणेन्द्रयागयोर्द्व्यन्तरितं व्यवधानं तच्चायुक्तमित्युक्तमेव। स च मुख्यः क्रमः पाठक्रमात् दुर्बलः। मुख्यक्रमो हि प्रमाणान्तरसापेक्षप्रधानक्रमप्रतिपत्तिसापेक्षतया विलम्बितप्रतिपत्तिकः। पाठक्रमस्तु निरपेक्षस्वाध्यायपाठक्रममात्रसापेक्षतया न तथेति बलवान्। स चायं मुख्यः क्रमः प्रवृत्तिक्रमाद् बलवान्। प्रवृत्तिक्रमे हि बहूनामङ्गानां प्रधानविप्रकर्षात् मुख्यक्रमे तु सन्निकर्षात्। प्रवृत्तिक्रमलक्षणम्।
सह प्रयुज्यमानेषु प्रधानेषु सन्निपातिनाम् अङ्गानाम् आवृत्त्यानुष्ठाने कर्तव्ये हि द्वितीयादिपदार्थानां प्रथमानुष्ठितपदार्थक्रमाद्यः क्रमः स प्रवृत्तिक्रमः। यथा प्राजापत्यपस्वङ्गेषु प्राजापत्या हि वैश्वदेवीं कृत्वा प्राजापत्यैश्चरन्तीति वाक्येन तृतीया निर्देशात् सेति कर्तव्यता का एककालत्वेन विहिताः अतस्तेषां तदङ्गानां चोपाकरणनियोजनप्रभृतीनां साहित्यं सम्पाद्यं। तच्च प्राजापत्यपशूनां सम्प्रतिपन्नदेवताकत्वेन युगपदनुष्ठानादुपपद्यते। तदङ्गानां चोपाकरणादीनां युगपदनुष्ठानमशक्यम् अतस्तेषां साहित्यमव्यवहितानुष्ठानात् सम्पाद्यम्। तच्चैकस्योपाकरणं विधाय परस्योपाकरणं विधेयम् एवं नियोजनादिकमपि। तथा च प्राजापत्येषु कस्माच्चित् पशोरारभ्य एकं सर्वत्रानुष्ठाय द्वितीयादिपदार्थस्तेनैव क्रमेणानुष्ठेयः स प्रवृत्तिक्रमः। सोऽयं श्रुत्यादिभ्यो दुर्बलः तदेवं संक्षेपतो निरूपितः षड्विधक्रमनिरूपेण प्रयोगविधिः। अधिकारविधिलक्षणं कर्मजन्यफलस्वाम्यबोधको विधिरधिकारविधिः। कर्मजन्यफलस्वाम्यं कर्मजन्यफलभोक्तृत्वं स च यजेत स्वर्गकामः इत्यादि रूपः। स्वर्गमुद्दिश्य यागं विरधतानेन स्वर्गकामस्य यागजन्यफलभोक्तृत्वं प्रतिपाद्यते। यस्याहिताग्ने रग्निर्गृहान् दहेत् सोऽग्नै क्षामवतेष्टाकपालं निर्वपेदित्यादिनाग्निदाहादौ निमित्ते कर्म विरधता निमित्तवतः कर्मजन्यपापक्षय रूपफलस्वाम्यं प्रतिपाद्यते। एवं अहरः संध्यामुपासीते त्यादिना शुचिविहितकालजीविनः संध्योपासनजन्यप्रत्यवायपरिहाररूपफलस्वाम्यं बोध्यते। तच्च फलस्वाम्यं तस्यैव योऽधिकारविशिष्टः अधिकारश्च स एव यद्विधिवाक्येषु पुरुषविशेषणत्वेन श्रूयते। यथा काम्ये कर्मणि फलकामना नैमित्तिके कर्मणि निमित्तनिश्चयः नित्ये संध्योपासनादौ शुचिविहितकालजीवितत्वं शुचिविहितकालजीवित्वम्। अतएव राजा राजसूयेन स्वराज्यकामो यजेते त्यनेन विधिवाक्येन स्वराज्यमुद्दिश्य विरधतापि न स्वराज्यमात्रकामस्य तत्फलभोक्तृत्वं प्रतिपाद्यते। किन्तु राज्यः सतः स्वराज्यकामस्यैव राजत्वस्याप्यधिकारी विशेषणत्वेन श्रवणात्। क्वचित्तु पुरुषविशेषणत्वेन श्रुतमप्यधिकारिविशेषणं यथा ध्ययनविधिसिद्धा विद्या क्रतुविधीनामर्थज्ञानापेक्षणीयत्वेन ध्ययनविधिसिद्धार्थज्ञानवन्तं प्रत्येव प्रवृत्तिः। एवमग्निसाध्यकर्मसु आधानसिद्धाग्निमत्ता अग्निसाध्यकर्मणामग्निपेक्षत्वेन तद्विधीनामाधानसिद्धाग्निमतं प्रत्येव प्रवृत्तिः। एवं सामर्थ्यमपि आख्यातानामर्थं ब्रुवतां शक्तिः सहकारिणीति न्यायात् समर्थं प्रत्येव विधिप्रवृत्तिः तदेवं निरूपितो विधिः। अथ मंत्रमीमांसा
प्रयोगसमवेतार्थस्मारका मन्त्राः तेषां च तादृशार्थस्मारकत्वेनैवार्थवत्वं न तु तदुच्चारणमदृष्टार्थं सम्भवति दृष्टफलकत्वे दृष्टफलकल्पनाया अन्यायत्वात् न च दृष्टस्यार्थस्मरणस्य प्रकारान्तरेणापि संभवान् मन्त्रात्मानं व्यर्थमिति वाच्यं मात्रैरेव स्मर्तव्यमिति नियमविध्याश्रयणात्। नियमविधिः नानासाधनसाध्यक्रियायामेकसाधनप्राप्तावप्राप्तस्य प्रापको विधिः नियमविधिः। ययाहुः विधिरत्यन्तमप्राप्तौ नियमः पाक्षिके सति तत्र चान्यत्र च प्राप्तौ परिसंख्येति गीयत इति अस्यार्थः। प्रमाणान्तरेण प्राप्तस्य प्रापको विधिरपूर्वविधिः यथा यजेत स्वर्गकाम इत्यादिः। स्वर्गार्थकयागस्य प्रमाणान्तरेण प्राप्तस्यानेन विधानात्। पक्षे प्राप्तस्य प्रापको विधिर्नियमविधिः यथा ब्रीहीन वहन्ति इत्यादिः। कथमस्य पक्षे प्रापकत्वमिति चेदित्थम् अनेन ह्यवघातस्य वैदुष्यार्थत्वं न प्रतिपाद्यते अन्वय व्यतिरेकसिद्धत्वात्। किन्तु नियमः स चाप्राप्तांशपूरणं वैदुष्यस्य हि नानोपायसाध्यत्वाद्यदावघातं परित्यज्य उपायान्तरं ग्रहीतुमारभते तदावघातस्याप्राप्तत्वेन प्राप्तांशपूरणमेवानेन विधिना क्रियते। अतश्च नियमविधावप्राप्तांशपूरणात्मको नियम एव वाक्यार्थः। पक्षे प्राप्तावघातस्य विधानमिति यावत्। परिसंख्याविधिः उभयोश्च युगपद प्राप्ता वितरव्यावृत्तिपरो विधिः परिसंख्याविधिः यथा पंचनखा भक्षा इति। इदं हि वाक्यं न पंचनखभक्षणरं तस्य रागतः प्राप्तत्वात् नापि नियमपरं पंचनखभक्षणस्य युगपत्प्राप्तेः पक्षे प्राप्त्यभावात्। अत इदमपंचनखभक्षणनिवृत्तिपरमिति भवति परिसंख्याविधिः। परिसंख्यायाः श्रौतित्वलाक्षणिकत्वभेदौ सा च द्विविधा श्रौतिलाक्षणिकी चेति। तत्र अत्र हेवावयन्तीति श्रौति परिसंख्या एवकारेण पवमानातिरिक्तस्तोत्रव्यावृत्तेरभिधानात् पंचनखा भक्षा इति तु लाक्षणिकी इतरनिवृत्तिवाचकपदाभावात्। अत एवैषा त्रिदोषग्रस्ता। परिसंख्याया दोषत्रयं च श्रुतहानि रश्रुतकल्पना प्राप्तबाधश्चेति। तदुक्तं श्रुतार्थस्य परित्यागादश्रुतार्थप्रकल्पनात् प्राप्तस्य बाधादित्येवं परिसंख्या त्रिदूषणा इति। श्रुतस्य पंचनखभक्षणस्य हानात् अश्रुता पंचनखभक्षणनिवृत्तेः कल्पनात् प्राप्तस्य चापंचनखभक्षणस्य बाधादिति। अस्मिंश्च दोषत्रये दोषद्वयं शब्दनिष्ठं प्राप्तबाधस्त्वर्थनिष्ठ इति दिक्। येषां तु प्रयोगसमवेतार्थस्मारकत्वं न सम्भवति तदुच्चारणस्यानन्यगत्या
दृष्टार्थकत्वं कल्प्यत इति नानर्थक्यमिति। अथ नामधेयमीमांसा नामधेयानां च विधेयार्थपरिच्छेदकतयार्थवत्वं तथा हि उद्भिदा यजेत पशुकाम इत्यत्रोद्भिदशब्दो यागनामधेयं तेन च विधेयार्थपरिच्छेदः क्रियते। तथा हि अनेन वाक्येनाप्राप्तत्वात् फलोद्देशेन यागो विधीयते। यागसामान्यस्य विधेयत्वाद् यागविशेष एव विधीयते। तत्र कोऽसौ यागविशेष इत्यपेक्षाया मुद्भिच्छब्दादुद्भिद्रूपो याग इति जायते। उद्भिदा यागेन पशुं भावयेदिति इत्यत्र सामानाधिकरण्येन